श्री सूर्य स्तोत्र। ओम श्री महागणाधिपतये नमः। ओम नमो भगवते आदित्यायाखिल जगतां आत्मस्वरूपेण कालस्वरूपेण चतुर्विध भूतनिकायानां ब्रह्मादिस्तंभपर्यन्तानां अंतर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्णव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति। अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति। एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीमद्भागवते द्वादशस्कन्धे श्रीयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु। ओम श्री महागणाधिपतये नमः। ओम नमो भगवते आदित्यायाखिल जगतां आत्मस्वरूपेण कालस्वरूपेण चतुर्विध भूतनिकायानां ब्रह्मादिस्तंभपर्यन्तानां अंतर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्णव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति। अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम्
अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीमद्भागवते द्वादशस्कन्धे श्रीयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्लव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभरजनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञाजगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति। अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीमद्भागवते द्वादशस्कन्धे श्रीयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्लव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभरजनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञाजगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी
स्वधर्माख्यात्मावस्थाने प्रवर्तयते अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति। एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीमद्भागवते द्वादशस्कन्धे श्रीयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्णव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञाजगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति। एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीमद्भागवते द्वादशस्कन्धे श्रीयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्णव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा
अंतर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकंपया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः श्रीमद्भागवते द्वादशस्कन्धे श्रेयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रम् श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्णव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभरजनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अंतर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकंपया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः श्रीमद्भागवते द्वादशस्कन्धे श्रेयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रम् श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्णव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः
आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभरजनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञाजगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः श्रीमद्भागवते द्वादशस्कन्धे श्रेयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्णव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभरजनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञाजगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः श्रीमद्भागवते द्वादशस्कन्धे श्रेयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव
उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञाजगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः श्रीमद्भागवते द्वादशस्कन्धे श्रेयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु। ॐ श्रीमहागणाधिपतये नमः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिलदुरितं वृजनबीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञाजगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः श्रीमद्भागवते द्वादशस्कन्धे
श्रीयाज्ञवल्क्यकृतं श्रीसूर्यस्तोत्रं श्रीसूर्यदेवार्पणमस्तु।